ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। चतुर्थ मंत्रतः उच्चारणं कुर्मः। इन्द्रियाणि हयानाहुः विषयांस्तेषु गोचरान् आत्मेन्द्रियमनोयुक्तम् भोक्तेत्याहुर्मनीषिणः यस्त्वविज्ञानवान् भवति अयुक्तेन मनसा सदा तस्येन्द्रियाण्यवश्यानि दुष्टाश्वा इव सारथेः यस्तु विज्ञानवान् भवति युक्तेन मनसा सदा तस्येन्द्रियाणि वश्यानि
तस्येन्द्रियाणि तदश्वा इव सारथेः सदश्वासारथेः यस्त्वविज्ञानवान् भवति यस्त्विज्ञानवान् भवति अमनस्कः सदा शुचिः अमनस्कस्ताशुचिः न स तत्पदमाप्नोति न सत्पदमाप्नोति संसारं चाधिगच्छति संसारं चाधिगच्छति यस्तु विज्ञानवान् भवति यस्तु विज्ञानवान् भवति समनस्कः सदा शुचिः समनस्कः सदा शुचिः स तु तत्पदमाप्नोति तत्पदमाप्नोति यस्मात् भूयो न जायते यस्मात् भूयो जायते। एतावता एतैः मन्त्रैः एतदेव सूचितं भवति यत् अस्माकम् अयं देहः इदं शरीरम् एव साधनमस्ति। साधनम् एव साध्यं प्रति नयति। अर्थात एतेन देहेन एव वयम् अस्माकं यत् प्राप्यं साध्यमस्ति तत् साधयितुं शक्नुमः। साध्येषु सांसारिकं यत् किमपि अस्ति तत् सर्वं तु अस्माकं कर्मणां पुण्यानां प्रभावेन अथवा दुष्कर्मणां पापानां प्रभावेन तत्सर्वं स्वयमेव साधितं भवति। तेषु यदि किमपि वयम् इष्टं कर्तुम् इच्छामः तर्हि तदर्थं प्रयासः करणीयः भवति। अतः पूर्वकृतं यदस्ति तत्फलं भोक्तुम् अपि साधनं, किमपि इष्टं करणीयं चेत् तदर्थम् अपि साधनं। संसारात् मुक्तिः प्राप्तव्या, बंधनेभ्यः मुक्तिः प्राप्तव्या, तर्हि तदर्थमपि अर्थात मोक्ष प्राप्तये अपि तदर्थमपि साधनं। साधनं तु देहः एव अस्ति। देहः अस्ति इत्युक्ते देहः कार्यकरणसङ्घातः उच्यते। एतस्मिन् देहे यथा स्थूलदेहः, स्थूलदेहे एव सूक्ष्मदेहः, सूक्ष्मदेहे विद्यमानानि इन्द्रियादीनि यानि सन्ति तेषाम् एकं निश्चितं स्थानं, सूक्ष्मदेहे विद्यमानि यानि इन्द्रियादीनि सन्ति तेषाम् एकं स्थानं स्थूलदेहे वर्तते। यथा चक्षुरिन्द्रियं श्रोत्रेन्द्रियम्, अतः यत्र यत्र सूक्ष्मेन्द्रियाणि तिष्ठन्ति तस्य स्थानस्य कृते तस्य तस्य इन्द्रियस्य आस्थानकम् अथवा गोलकम् इति उच्यते। यथा श्रोत्रेन्द्रियमस्ति तस्य गोलकमस्ति कर्णशष्कुली। शष्कुली इत्युक्ते जलेबी इव आकारः भवति, यतः शष्कुली इति उच्यते।
कर्णशष्कुली, शष्कुली इत्युक्ते तथा गोलाकारः इति। अतः कर्णशष्कुली इति श्रोत्रेन्द्रियस्य स्थानं, तथैव चक्षुरिन्द्रियस्यपि स्थानम् अस्माकं द्वे नेत्रे स्तः। यथा ज्ञानेन्द्रियाणां स्थानानि सन्ति तथैव कर्मेन्द्रियाणामपि स्थानानि सन्ति, पादहस्तादयः। एवं एतेषां सर्वेषाम् एकैकं निश्चितं स्थानं भवति। ततः एव विषयाणाम् अधिग्रहणं भवति। विषयाः एव सुखात्मकाः दुःखात्मकाः, एवं संपूर्ण प्रक्रिया अस्ति। अतः एतेषु अपि तारतम्यता अस्ति। तत्सर्वमपि दर्शयितुम् अग्रिममन्त्राणां प्रकरणं भवति। अत्र पूर्वमन्त्रे यदुक्तं यत् यदि विज्ञानवान् अस्ति, समनस्कः अस्ति, सदा शुचिः अस्ति इति केचन ये गुणाः दर्शिताः, तद्युक्तः यः अस्ति सः तत् विष्णोः पदं प्राप्नोति। अतः किं तत् पदं, किं तत् परं पदम् इति यदा जिज्ञासा भवति तदा तदर्थं जिज्ञासा समाधानाय अग्रिममन्त्रः उच्चारणं कुर्मः। विज्ञानसारथिर्यस्तु विज्ञानसारथिर्यस्तु मनः प्रग्रहवान् नरः सोऽध्वनः पारमाप्नोति तद्विष्णोः परमं पदम्। पदम् सोऽध्वनः परमाप्नोति तद्विष्णोः परमं पदम्। ज्ञान सारथिः यः तु मनः प्रग्रहवान् नरः सः अध्वनः पारम् आप्नोति तत् विष्णोः परमं पदम्। यः नरः, अन्वयं पश्यामः। यः नरः तु विज्ञानसारथिः मनः प्रग्रहवान् सः अध्वनः पारं विष्णोः तत् परमं पदम् आप्नोति इति अन्वयः। एकैकस्य पदस्य अर्थं पश्यामः। यः नरः, यः नरः अर्थात पूर्वोक्तः प्रकरणे यस्तु विज्ञानवान् भवति यस्तु अविज्ञानवान् भवति इत्यादि यः यः इति यदुच्यते। यः नरः इत्युक्ते यः रथे उपविष्टः स्वामी, यस्य नियन्त्रणे बुद्धिः अस्ति। मनः अपि बुद्धिद्वारा तस्य नियन्त्रणे अस्ति। इन्द्रियाणि अपि मनद्वारा तस्य नियन्त्रणे अस्ति। अर्थात अश्वाः, वल्गा, रशना, रशनया
अश्वाः नियन्त्रणे, रशना बुद्ध्या नियन्त्रणे, बुद्धिः स्वामिनः नियन्त्रणे। एवं चेत् संपूर्ण रथः नियन्त्रणे। तद्वत् अत्र इन्द्रियाणि मनसा नियन्त्रणे, तथैव मनः बुद्धिद्वारा, बुद्ध्या अथवा बुद्धेः नियन्त्रणे, बुद्धिः स्वामिनः नियन्त्रणे। एवं क्रमशः नियन्त्रणमस्ति यस्य नरस्य सः नरः। अतः यः इदः नरः इत्युक्ते पूर्वोक्तः जनः। पूर्वोक्तः जनः तु, तु इति पक्षान्तरे, पक्षान्तरे अर्थात यस्य नियन्त्रणे यस्य च नियन्त्रणे नास्ति इति। अतः यस्य नियन्त्रणे इति पक्षान्तरे तु विज्ञानसारथिः। विज्ञानसारथिः, विज्ञानपदस्य उपयोगः अस्ति बुद्धिः। सारथि इति बुद्धिस्थानीयः सारथिः। अतः विवेक बुद्धिरूपः सविज्ञानः सारथिः इत्यर्थः। विज्ञानसारथिः इत्युक्ते यः विवेक बुद्धियुक्तः अस्ति, विवेकेन व्यवहर्तुं शक्नोति, सामर्थ्यमस्ति, अर्थात विज्ञानसहितः अस्ति। बुद्धिसहितः इत्युक्ते बुद्धियुक्तः सः यः, सः सारथिः इति विज्ञानसारथिः इति रथस्वामिनः विशेषणमस्ति बहुव्रीहि समासद्वारा। तथैव मनः प्रग्रहवान् एकं पदमस्ति, अर्थात मनः प्रकृष्टेन गृहीतम् अस्ति यस्य सः इत्युक्ते रथस्वामी, यस्य नियन्त्रणे सम्यक्तया मनः गृहीतमस्ति, प्रगृहीतमस्ति तादृशः इत्युक्ते प्रगृहीतमनाः। सः, सः इत्युक्ते विद्वान्। अध्वनः पारम्, अध्वनः पारम् इत्युक्ते संसार पारम्। अध्वनः इत्युक्ते मार्गः, गतिः। कः गतिः? संसार गतिः। अतः संसार गतेः पारम् इत्युक्ते संसार पारम् इत्यर्थः अध्वनः पारम्। विष्णोः अर्थात परमात्मनः तत् परमम् अर्थात प्रकृष्टं तत् पदम। पदम इत्युक्ते स्थानम, स्थानम इत्युक्ते स्वरूपम इति। आपनोति, आपनोति नाम समधिगच्छति इति पदार्थः। इदानीं सामान्यम् अर्थम् एकवारं पश्यामः। यः रथस्वामी, रथस्वामिनः नियन्त्रणे एव इदानीं सम्पूर्णम् अस्ति इत्युक्ते सारथिः अपि रथस्वामिनं शृणोति, तदनुसारं तस्य आज्ञा पालनं करोति। रथस्वामी अपि जानाति मया कुत्र गन्तव्यमस्ति, अतः यत्र गन्तव्यमस्ति तत् सारथिं सूचयति। तस्मात् सारथी तेन योग्येन मार्गेण रथं नयति। रथः अपि योग्य मार्गद्वारा कदा गन्तुं शक्नोति? यदा अश्वाः सम्यक् साधिताः सन्ति। अन्यथा इतस्ततः एकः अश्वः अन्यत्र किमपि खादितुं गच्छति, अपरः अश्वः अन्यत् किमपि खादितुं गच्छति, मध्ये अस्ति सः किमपि अन्यत् दृष्ट्वा धावनं करोति। एवं चेत् रथस्य गतिः सम्यक् भवितुं नार्हति। इति दृष्टान्तद्वारा अस्माभिः अस्माकं स्थितिः अवगन्तुं शक्यते। अस्माकं स्थितिः अपि तथैव अस्ति। यदि मनः, बुद्धिः
अस्माकं नियन्त्रणे अस्ति इत्युक्ते विवेकपूर्वकं बुद्धिः व्यवहारं कर्तुं शक्नोति। तर्हि तस्य व्यवहारस्य कारणमस्ति अहमेव तस्य बुद्धेः स्वामी आत्मा इति। मम कारणात् एव बुद्धिः व्यवस्थिता तिष्ठति, बुद्धिः विवेकेन व्यवहर्तुं शक्नोति। अतः बुद्धिः यदा सम्यक् व्यवहर्तुं शक्नोति, विवेकेन व्यवहर्तुं शक्नोति, विवेकवती बुद्धिः अस्ति, विचारं कर्तुं शक्नोति, तदा मनः अपि तस्य नियन्त्रणे तिष्ठति। मनः तस्य नियन्त्रणे तिष्ठति इत्युक्ते सम्यक् मनः बोधयति। अतः मनः यदि योग्यरीत्या व्यवहरति, व्यवहारं करोति, तस्मात् कारणात् विषयाः ये सन्ति ते, अर्थात् कुत्र कुत्र इन्द्रियाणि गच्छेयुः न गच्छेयुः, पुरतः आगतं सर्वमपि दृश्यम् अस्ति, परन्तु कस्मिन् दृश्ये दृष्टिः पातनीया, कस्मिन् न पातनीया इति अस्माकं नियन्त्रणे भवति। मनः यदि नियन्त्रणे अस्ति तर्हि तत् सम्भवति। आहत्य किम् अस्तु किं भवतु अथवा किं मास्तु इति निर्णयशक्तिः सम्भवति। यदा निर्णयशक्तिः सम्भवति तदनुसारं व्यवहारः शक्यते। अन्यथा बहूनां स्थितिः भवति, हाई सुगर अस्ति, बहूनि वस्तूनि सन्ति न भोक्तव्यानि, परन्तु सर्वेषां पुरतः न भुङ्क्ते चेत् एकाकी यदा भवति तदा स्वयं स्वीकृत्य खादति, अन्ततो गत्वा कष्टं प्राप्नोति। तावदेव न, सम्यक् देहः सम्यक् अस्ति, सर्वं सुष्ठु अस्ति, समस्या कापि नास्ति, अतः यत्किमपि भुङ्क्ते न भुङ्क्ते यथा कथञ्चित् जीवति व्यवहरति, 10-15 वर्षाणाम् अनन्तरं ज्ञायते किमपि एकं शरीरे समस्या काचित् उद्भूता अस्ति। कदाचित् किडनी कार्यं न करोति, कदाचित् लीवर सम्यक् न भवति, कदाचित् कापि समस्या, कदाचित् काचित् समस्या। सर्वं सम्यक् अस्ति अवगन्तुं न शक्यते, नियन्त्रणं नास्ति, परिणामः कदाचित् देहे सर्वं सम्यक् नास्ति तथापि इन्द्रियेषु मनसि नियन्त्रणं नास्ति, तथापि दुष्परिणामः। सामान्यतया व्यवहारे द्रष्टुं शक्नुमः, यदा सूक्ष्म विषयस्य व्यवहारः करणीयः अस्ति, आत्मविषयक बोधः प्राप्तव्यः अस्ति, तत्र तु संपूर्ण दृष्टिः एव परिवर्तनीया भवति। समग्रतया अर्धवृत् करणीयं भवति। एवं चेत् यदि नियन्त्रणं नास्ति तर्हि न संभवति। अतः यः विज्ञानसारथिः अस्ति इत्युक्ते विवेकबुद्धियुक्तः यः अस्ति, पुनः मनः प्रग्रहवान् अपि अस्ति, इत्युक्ते मनसि सम्यक् प्रकृष्टेन निग्रहः अस्ति, नियन्त्रणम् अस्ति, यथा चिन्तयति तथैव मनः व्यवहरति। ध्यान काले कुत्रापि न गन्तव्यं, केवलम् आत्मचिन्तनं चेत् आत्मचिन्तनम् एव करोति, नान्यत् कुत्रापि गच्छति न च गन्तुम् इच्छति। एवं यदा स्थितिः भवति जनस्य, तदा सः जनः निश्चयेन आत्मसाक्षात्कारं कर्तुं शक्नोति, तत्र सन्देहः नास्ति। अतः सः अध्वनः पारं गच्छति, अर्थात् संसारं पारं कर्तुं शक्नोति इति सः तरितुं शक्नोति। तदेव तद् यद् विष्णोः पदमस्ति तद् विष्णोः पदं प्राप्नोति। विष्णोः पदं प्राप्नोति इत्युक्ते यदि सगुणोपासकः अस्ति, यतो हि सर्वे उपासकाः सगुण निर्गुण भेदेन भवन्ति, अतः सगुणोपासकाः सः स्व इष्टदेवं प्राप्नोति, इष्टदेवस्य कृपां प्राप्नोति, इष्टदेवस्य स्वरूपं प्राप्नोति, इष्टदेवस्य पदं प्राप्नोति।
इष्टदेवस्य लोकं वा प्राप्नोति। निर्गुणोपासकः अस्ति तदा सः साक्षात् इष्टदेवस्य निर्गुणस्वरूपं यदस्ति तत्स्वरूपमेव प्राप्नोति। अतः तत्स्वरूपं प्राप्नोति इत्युक्ते पुनर्जन्मादि तस्य न विद्यते। अतः सः संसारपारं भवति, अध्वनः पारं गच्छति इत्यर्थः। भाष्यं पश्यामः। विज्ञानसारथिर्यस्तु यः विवेकबुद्धिसारथिः पूर्वोक्तः यः मनः प्रग्रहवान् प्रगृहीतमनः समाहितचित्तः सन् मनः शुचिः शुचिः नरः विद्वान् विद्वान् सः अध्वनः संसारगतेः संसारगतेः पारं परमेव अधिगन्तव्यम् इत्येतत् पारं परमेव अधिगन्तव्यम् इत्येतत् आप्नोति मुच्यते सर्वसंसारबन्धनैः आप्नोति मुच्यते सर्वसंसारबन्धनैः तत् विष्णोः व्यापनशीलस्य ब्रह्मणः परमात्मनः तद्विष्णोः व्यापनस्य ब्रह्मणः वासुदेवाख्यस्य वासुदेवाख्य परमं प्रकृष्टं परमं पदं स्थानं पदं स्थानं स तत्त्वम् इत्येतत् यत् असौ आप्नोति विद्वान् विज्ञानसारथिः। विज्ञानसारथि अर्थात विवेक बुद्धि सारथि, तस्यैव अनुवादः दत्तः पर्यायवाची। विज्ञान सारथि विवेक बुद्धि सारथि अर्थात यस्य सारथिः बुद्धिः विवेकवती अस्ति सः विज्ञान सारथिः। कः सः? यः इत्युक्ते पूर्वोक्तः। पूर्वोक्तः अर्थात प्रकरणे यस्य निरन्तरम् उल्लेखः क्रियते सः मनः प्रग्रहवान्, तस्यैव विशेषणमस्ति प्रगृहीतमनः अर्थात यस्य नियन्त्रणे मनः वर्तते। इत्युक्ते मनसः नियन्त्रणम् इत्युक्ते किम्? मनः किमर्थं कथं कदा कुत्र पलायनं करोति? यदा आकांक्षाः भवन्ति, संशयाः भवन्ति, इच्छाः भवन्ति, कामनाः भवन्ति, किमपि प्राप्तुम् इच्छति। यदा किमपि प्राप्तुम् इच्छति तदा तदर्थं तस्य मनसि विचारः भवति। तदेव उच्यते संशय विकल्पाः। एवं वा तथा वा एतेन मार्गेण वा तेन मार्गेण वा कथं प्राप्तव्यमेव, कुत्र लभ्यते, कथं लभ्यते इति निरन्तरं विचारः प्रचलति। यदा निरन्तरं विचारः प्रचलति तदा तस्य बुद्धौ मनसि शान्तिः न भवति। शान्तिः कदा भवति? यदा विचारः न भवति। अतः सर्वेषाम् अनुभवः अस्ति। योगशास्त्रे किमुच्यते? एकस्मिन् आसने द्वयोः हस्तयोः चिन्मुद्रादिकं काचिदेका मुद्रां काञ्चिदेकां मुद्रां विरच्य
अनन्तरं तत्र उपविश्य नेत्रे निमील्य सर्वान् विचारान् त्यक्त्वा एकमेव विचारं करोतु। एकमेव विचारं करोतु इत्युक्ते सर्वे विचाराः इत्युक्ते उद्वेगं यच्छन्ति। एकमेव विचारं करोतु अर्थात परमात्मनः एव विचारं करोति चेत् परमात्मनः स्वरूपं किं शान्तस्वरूपम् अस्ति। विष्णोः ध्यानं करोतु इति वदति चेत् विष्णोः ध्यानं करोति इत्युक्ते परमात्मा विष्णुः तस्य शान्तस्वरूपः स्मितमुखं मुखे शान्तिः देहस्य चरणयोः सर्वत्र यत्र कुत्रापि दृष्टिः गच्छति शान्तिः एव अनुभूयते। शान्तिः अनुभूयते इत्युक्ते सर्वेपि विचाराः निर्गताः तदा शान्तिः अस्ति। यथा सुषुप्तौ सुषुप्तौ महती शान्तिः अस्ति। किमर्थं? केऽपि विचाराः न सन्ति, कापि कामना नास्ति, किमपि चिन्तनं नास्ति, अतः शान्तिः। शान्तिः इत्युक्ते तस्य अर्थः एव अस्ति सर्वकामनानां सर्वविचाराणाम् उपशमनम्। यदा उपशमनं भवति मनसि यदि प्रश्नः अस्ति तर्हि तस्य प्रश्नस्य उत्तरं प्राप्तव्यम्। कमपि पृच्छामः अथवा चिन्तयामः पठनसमये ग्रामेटिकल प्रश्नः कश्चन भवति, अस्य धातोः कः अर्थः इति। अनुक्षणं धातुकोशं स्वीकुर्मः अथवा अस्य शब्दस्य कः अर्थः इति अनुक्षणं शब्दकोशं स्वीकुर्मः, तं शब्दं पश्यामः, तस्य अर्थं यदा प्राप्नुमः अनुक्षणं पुनः समाधानं प्राप्यते। समाधानं प्राप्यते इत्युक्ते तद् विषयकं चिन्तनं विचारः समाप्तः। अतः सः विचारः यदा समाप्तः तदा चित्ते या वैचारिक विक्षिप्तता आसीत् सा वैचारिकी विक्षिप्तता समाप्ता भवति। अतः तदेव चित्तम् उच्यते समाहित चित्तम्। तादृशं यस्य चित्तम् अस्ति सः समाहित चित्तः। अतः समाहित चित्तः सन् इति भाष्यकारेण उक्तम्। प्रगृहीत मनः इत्युक्ते समाहित चित्तः सन् तादृशः भूत्वा इत्यर्थः। तादृशः भूत्वा इत्युक्ते मनसि यदा विचाराः भवन्ति भिन्नं भिन्नं चिन्तनं कामनाः भवन्ति तदुच्यते मनसः अपावित्र्यम् अपवित्रता। मनसि किमपि नास्ति चेत् मनः शुद्धम् अर्थात मनसः अशुद्धता रागद्वेषादि द्वारा कामनादि द्वारा अशुद्धता भवति। तत्सर्वं यदि नास्ति समाहित चित्तः अस्ति चेत् सः शुचिः अर्थात पवित्रः। तादृशः शुचिः यस्य मनसि पावित्रमिदानीं वर्तते सः नरः सः विद्वान्। सः विद्वान् अध्वनः संसारगतेः पारम अर्थात परमेव अधिगन्तव्यम्। परमेव अधिगन्तव्यम् इत्युक्ते परम श्रेष्ठम् उत्कृष्टम् इत्युक्ते सर्वश्रेष्ठं किं सर्वोत्कृष्टं किम् आत्मा एव। आत्मलाभः एव सर्वश्रेष्ठ लाभः। आत्मलाभात् परं नास्त्यन्यः कश्चनपि लाभः। आत्मज्ञानात् परं नास्त्यन्यत् किमपि ज्ञानं। तदेव श्रेष्ठमस्ति तदेव परं परमेव अधिगन्तव्यम् इति एतत् सः आप्नोति। आप्नोति इत्युक्ते अधिगच्छति प्राप्नोति इत्यर्थः। परमेव आप्नोति इत्युक्ते संसार बन्धनेभ्यः मुक्तः भवति। अतः सर्व संसार बन्धनैः मुच्यते। यदा परमाप्नोति पुनः
संसार बंधनम तस्य न तिष्ठति यतो हि संसार बंधनम मुक्त्वा एव सह परम प्राप्नोति अतः अध्वनः पारम इति उच्यते। अध्वनः पारम संसारगतेः पारम संसारगतेः पारम यदा आत्मस्वरूपम् आत्मलाभं प्राप्नोति अथवा यस्य ईश्वरस्य उपासकः के ईश्वरं पास यदा है इसलिए मैंने रखा है आपके लिए, पर तत्र है यदा तो सः गच्छति प्राप्नोति बाकी तदा। सब रखूं। नमस्कार करने के लिए भगिनी भवती म्यूट करोतु। आपका ट्रैवल सुखमय हो। धन्यवाद। पहुंचने के बाद एक हाँ मैसेज जरूर कर दीजिए। गणेश भगिनी म्यूट करोतु। मिलना होगा ही। हाँ मिलते ये हैं। नेक्स्ट वीक नहीं है क्लास, ये वाला नहीं वीक नेक्स्ट नहीं वीक है, नहीं है, इस फ्राइडे को नहीं, इस थर्सडे ऐसा को थर्सडे, नहीं है, और नेक्स्ट थर्सडे को भी नहीं। नेक्स्ट थर्सडे को होगा ना। दिवाली आपने बोला था ना, इसलिए नहीं बोला। इस थर्सडे को दिवाली है, हाँ ये वीक में दिवाली है, उसके बाद के फिर थर्सडे चालू को होगा ना हाँ, उसका तो 7 या 8 तारीख को है। हाँ 7 धनश्री भगिनी कृपया म्यूट मध्ये भवतु भगिनी। कैसे चालू हो गया? स्वामी जी बंद हो गया तुम आपका। नहीं चक्के म्यूट करो ऐसा ये बोला, तो चालू कैसे हो गया ये? चलो ठीक है, चलो चलो चलो, ठीक है। तो मुझे आप बताइए, पुनः भवत्याः अगर आपको हुआ आने का तो मुझे म्यूट मैसेज करो कर तो दीजिए। म्यूट। जरूर जरूर। और आपका हाँ ये चालू है अभी? बाद में बात करते हैं, कल आप फोन कीजिए मुझे, मैं करती और हूँ। वो चेक पोस्ट चेक म्यूट करेतुं शक्यते। कोई घर पे है ना? हाँ मैं भूल गई पूरा। भवती म्यूट करोतु। भवत्याः कारणतः सम्पूर्ण वर्गः इदानीं स्वामीजी भवान् म्यूट् कर्तुं शक्यते? भवानेव कर्तुं शक्यते भवता महोदय। करती हूँ आपको। मया कथं कर्तुं शक्यते? तत्र गत्वा एतत् नोदयति चेत् अरे अंदर भी लो। पार्टिसिपेंट क्या आलू को एवं 3 डॉट्स મારા મ્યુટ અનમ્યુટ કરવાનું હે, અનમ્યુટ થઈ ગયું છે, મ્યુટ કરવાનું છે, म्यूट करवानु छे। अत्र आवली दृश्यते खलु महोदय, तत्र गत्वा निर्वापनीयम् इति। तत्रापि मया पठनीयं भविष्यति। अस्तु इदानीं गता एषः एव विक्षेपः। मनः अशान्तं भवति खलु, प्रत्यक्षम् अनुभूयते। अतः यदा एषा स्थितिः भवति तदा परमात्मा न प्राप्यते। परमात्मनः प्राप्त्यर्थं मनसः शान्तिः आवश्यकी भवति। सर्वसंसारैः सह भवति। वयं किमपि कर्तुं न शक्नोति अत्र अशान्ति। कर्तुं शक्यते, क्लास् वर्गः स्थगनीयः भवति तावदेव। अस्तु तद् विष्णोः इत्युक्ते विष्णु इति पदस्य व्याख्यां करोति भगवान्। व्यापनशीलः व्यापनशीलत्वात् विष्णुः सर्वव्यापकः। अतः उच्यते वासनात् वासुदेवस्य। वासुदेवः इत्युक्ते वासनात् वासुदेवः। वासनात् वासुदेवः इत्युक्ते सर्वव्यापकः, सर्वत्र भवति इति। अतः वासनात् वासुदेवः। वसन्ति अस्मिन् सर्वाणि भूतानि। उच्यते वसन्ति अस्मिन् इति सर्वाणि भूतानि इति वासुदेवः। व्यापनशीलत्वात् वासुदेवः, सर्वव्यापकत्वात् वासुदेवः। विष्णुः इति विष्णुः वासुदेवः। एवं विष्णोः इति विष्णु इति पदस्य अर्थः भवति, अर्थात् विष्णोः व्यापनशीलस्य ब्रह्मणः
यह ब्रह्म परमात्मा सर्व यस्य शीलः इत्युक्ते स्वभावः अस्ति सर्वव्यापकत्वम्। किमस्ति शीलः इति कथनेन कः अर्थः? स्वाभाविकतया केचन तथा भवन्ति, जनान् दृष्ट्वा ते यच्छन्ति। कुत्रचित् गुरुकुलं गच्छति, वैदिक गुरुकुलम् अस्ति, स्वाध्यायः अध्ययनं प्रचलति, तत्र किमपि दत्त्वा आगच्छति। कुत्रचित् आश्रमं गच्छति, तत्र उत्तम कर्माणि भवन्ति, सेवा कार्यं भवति, दत्त्वा आगच्छति। कुत्रचित् संस्कृत पठन पाठन कार्यं भवति, साहाय्यं करोति, किमपि पश्यति। स्वामिनः सन्ति, गच्छति, चरणस्पर्शं करोति, किमपि स्थापयित्वा आगच्छति। इत्युक्ते शीलः इति उच्यते। कुत्रचित् किं भवति, किमपि दातुं फोर्स् करणीयं भवति, किमपि ददातु, दत्त्वा आगन्तव्यं, तत्र गच्छति चेत् किमपि दत्त्वा आगच्छतु इति वक्तव्यं भवति। अतः तस्य स्वभावः दातुं नास्ति, दानस्य स्वभावः नास्ति, परन्तु दातुं कोऽपि वदति चेत् ददाति इति भेदः भवति। अत्र व्यापनशीलः यदा उच्यते तदा शीलः इत्युक्ते स्वभावः एव अस्ति, स्वभावतः सर्वत्र परमात्मा व्याप्तः अस्ति। परमात्मनः व्याप्त्यर्थं फोर्स् आवश्यकं नास्ति, इच्छा आवश्यकी नास्ति, किमपि करणीयम् इति नास्ति। स्वयमेव स्वाभाविकतया परमात्मा सर्वेषु सर्वत्र सर्वस्थानेषु सर्वकालेषु भवति एव। अतः उच्यते व्यापनशीलः। तस्य व्यापनशीलस्य ब्रह्मणः परमात्मनः इत्युक्ते कः सः? वासुदेवः। वासुदेवाख्यस्य परमं, परमम् अर्थात् प्रकृष्टं यत् पदं स्थानं, तत् स्थानं तत् पदं सतत्वं, तत्त्वसहितम्, अर्थात् परमात्मनः एष स्वरूपः, परमात्मा एवं कथमिति सच्चिदानंद स्वरूपः। तदा अयम् अपि साधकः सच्चिदानंद स्वरूपं प्राप्नोति, अधिगच्छति, अवगच्छति इत्यर्थः। अर्थात् सतत्वम् इदमेतद् यदस्ति तत् सः असौ आप्नोति, असौ विद्वान् तत् प्राप्नोति इति तस्य अर्थः अस्ति। अत्र मनः प्रग्रहवान् नरः इति उच्यते। नरः इत्युक्ते ईशावास्योपनिषदि अपि नर इति पदस्य अर्थः अस्माभिः दृष्टः आसीत्। कुर्वन्नेवेह कर्माणि जिजीविषेत् शतं समाः, एवं त्वे नान्यथेतोऽस्ति स कर्म लिप्यते नरे, न कर्म लिप्यते नरे। अर्थात नरः इति नयति इति नरः, व्याख्या अस्ति नयति इति नरः। यः नयति, संसारं नयति अथवा संसार पारं नयति। कर्माणि कृत्वा संसारे सुखभोगं प्राप्नोति अथवा सर्वाणि कर्माणि त्यक्त्वा सः परमात्म स्वरूपं, परमात्म स्वरूपे तिष्ठति, परमात्म स्वरूपम् अधिगच्छति। उभयत्रपि सः नयति, तस्मात् नरः इति उच्यते। इत्युक्ते किम्? आचार्याः वदन्ति नाम रूपादिकं सर्वमपि जगत् पृष्ठतः त्यक्त्वा अग्रे एव गच्छति, प्रत्यगात्माभिमुखिनं करोति इति नरः। नरस्य व्याख्या अस्ति नयति इति नरः, अर्थात नाम रूपादिकं सर्वमपि जगत् पृष्ठतः त्यक्त्वा अग्रे एव गच्छति। अग्रे एव गच्छति इत्युक्ते प्रत्यगात्माभिमुखिनं करोति इति नरः। प्राप्येमां कर्मभूमिं न चरति मनुजो यस्तपो मंदभाग्यः।
इति उच्यते। इमां कर्मभूमिं प्राप्य अर्थात मनुष्य रूपेण जन्म प्राप्य, मनुष्य रूपेण जन्म एव तस्य कर्मभूमिः अस्ति, अन्यथा भोगभूमिः अस्ति। पशुरूपेण जन्म भोगभूमिः, तथैव देवरूपेण अपि जन्म तदपि भोगभूमिः अस्ति। मनुष्य रूपेण कर्म प्राप्नोति तदेव अत्र एषा या भूमिः अस्ति सा कर्म भूमिः अस्ति। अतः इमां कर्म भूमिं प्राप्य मनुष्यः यदि न चरति न आचरति, अर्थात यदि सः अध्यात्म मार्गं प्रति न गच्छति, स्वजीवनम् अध्यात्म द्वारा धन्यं यदि न करोति, सः यः तपः न चरति, तपश्चर्यां न करोति, सः मंदभाग्यः इति शास्त्रेषु उच्यते। अतः एतेन मंत्रेण स्पष्टतया सूचितं भवति, सः एव मनुष्यः, यः मनुष्यः एतादृशः भवति। कीदृशः भवति? विज्ञान सारथिः मनः प्रग्रहवान् भवति, सः मनुष्यः एव मनुष्यः नरः इति व्याख्यायाम् आगच्छति इत्यर्थः। अग्रिममन्त्रस्य संगतिः। अधुना यत् पदं गन्तव्यम्, अधुना तस्य इन्द्रियाणि स्थूलानि आरभ्य सूक्ष्मतारतम्यक्रमेण प्रत्यगात्मतया अधिगमः कर्तव्यः। इति एवमर्थमिदमारभ्यते। अधुना, अधुना इत्युक्ते एतावता यत् वर्णनं कृतं तदनन्तरम् इदानीं यत् वर्ण्यते तदधुना वर्णनमिति। अधुना एतस्मिन् समये इदानीं यत् पदं गन्तव्यम्। किं पदं गन्तव्यं? तद्विष्णोः परमं पदं गन्तव्यम् इति उक्तम्। तद्विष्णोः यत् परमं पदं गन्तव्यम् अस्ति, तदर्थं तस्य इन्द्रियाणि स्थूलानि आरभ्य सूक्ष्मतारतम्यक्रमेण प्रत्यगात्मतया अधिगमः कर्तव्यः। अर्थात तस्य परमपदस्य विष्णोः पदस्य अधिगमः कर्तव्यः अस्ति, तत्पदं प्राप्तव्यमस्ति। तत्पदं प्राप्तव्यं चेत् कथं प्राप्तव्यम्? अत्र देहः, देहे इन्द्रियाणि, मनः, बुद्धिः, आत्मा। अर्थात आत्मावबोधार्थं बुद्धिः इति अपि बोद्धव्या, पुनः मनः अपि बोद्धव्यम्, इन्द्रियाणि अपि बोद्धव्यानि। अथवा विपरीतक्रमेण गच्छामः, इन्द्रियाणि बोद्धव्यानि, मनः बोद्धव्यम्, यतो हि इन्द्रियाणां पृष्ठतः मनः, इन्द्रियाणां संचालनं मनसा। अतः इन्द्रियाणामपि आत्मा संचालकः मनः। मनसः संचालिका बुद्धिः इत्युक्ते मनसः अपि आत्मा संचालिका बुद्धिः। बुद्धिः अपि आत्मनः चैतन्येन ब्रह्मणः एव बुद्धि अपि बुद्धिः भवति, अन्यथा बुद्धिः तु स्वयं जड़ पदार्थः विद्यते।
अतः तस्यापि आत्मा तदा यदि अवगन्तव्यं चेत् एतदपि एतेषामपि सूक्ष्म तारतम्यक्रमेण एक अनन्तरम् एकम् एकस्य अपरं प्रत्यक् तस्य अपरं प्रत्यक् तस्य अपरं प्रत्यक् एवम् अवगन्तव्यं भवति। अन्यथा सामान्य शब्दैः ज्ञातव्यं चेत् अस्माकं परिचयः इत्युक्ते कः? अस्माकं परिचयः इत्युक्ते अहम् अमुकः इति। अमुकः इति तदानीं वयं नाम वदामः, अजयगौतमः इति वदामः, अमुकः। इदानीम् अमुकः इति यदा उच्यते तदा अमुकस्य चित्रं किम् आगच्छति? तस्य मुखं, तस्य देहः, तदेव चित्रम् आगच्छति। अतः अयं देहः इत्यादिकं यद् दृश्यते तदेव वास्तविकं वा? तद् वास्तविकं नास्ति। अहम् इति कथनेन देहः इति अहम् इति आत्मा इति अभवत्। अतः ये विरोचनादयः ते किम् अवगतवन्तः? देहः एव आत्मा इति। बहवः इदानीमपि देहः एव आत्मा इति चिन्तयन्ति। अतः देहस्य कृते एव सर्वविधं कार्यं, देहनिमित्तमेव तेषां प्रवृत्तिः। मनः इति तेषां विषयः एव नास्ति। केचन देह अपेक्षया मनः इति चिन्तितवन्तः, मनः आत्मा। अतः मनसः सन्तुष्ट्यर्थम् एव कार्यम्। केचन मनः अपेक्षया मनसः अपेक्षया बुद्धि इति चिन्तयित्वा बुद्धिरात्मा इति अहं तत् चिन्तयन्ति चेत् बुद्धिनिमित्तमेव तेषाम्। अर्थात् सदा सर्वदा तेषां चिन्तनं सर्वं तादृशमेव वैचारिकं बुद्धियुक्तं वैज्ञानिकम्। अतः तादृशाः वैज्ञानिकाः भवन्ति, अन्वेषकाः भवन्ति, संशोधकाः भवन्ति। एवं क्रमशः स्थितिः भवति। परन्तु परमं यदात्मतत्त्वम् अस्ति तदात्मतत्त्वम् एव सर्वश्रेष्ठम्। परन्तु एतेषां स्थितिः कथमस्ति? स्थूलतः आरभ्य इन्द्रियाणि स्थूलानि आरभ्य सूक्ष्मतारतम्यक्रमेण। अर्थात अत्र स्थूलम् इति उक्तम्, इन्द्रियाणि स्थूलानि। इन्द्रियाणि तु स्थूलानि न सन्ति। इन्द्रियम् एव इन्द्रियमपि इन्द्रियस्य विषयः न भवति। चक्षुरिन्द्रियमपि चक्षुरिन्द्रियस्य विषयः न भवति। चक्षुरिन्द्रियम् इन्द्रियं स्वम् अपि स्वात्मानमपि विषयीकर्तुं न शक्नोति। इन्द्रियमपि सूक्ष्ममेव अस्ति, परन्तु सूक्ष्मतायामपि तारतम्यक्रमेण यदा उच्यते तदा स्थूलं सूक्ष्मम् इति क्रमः। उदाहरणं यथा पृथिवी अस्ति स्थूला, पृथिव्याः अपेक्षया जलं सूक्ष्मम्, जलस्य अपेक्षया अग्निः सूक्ष्मः, अग्नेः अपेक्षया वायुः सूक्ष्मः, वायोः अपेक्षया आकाशः सूक्ष्मः। अतः जलमपि यद्यपि सूक्ष्मम् उच्यते पृथिव्याः अपेक्षया, अग्निरपि सूक्ष्मः उच्यते जलस्य अपेक्षया, वायुरपि सूक्ष्मः उच्यते परम् अग्नेः अग्नि इत्यादीनाम् अपेक्षया, अग्निः जलं पृथ्वी इत्यादि अपेक्षया वायुः सूक्ष्मः, ततोपि सूक्ष्मः आकाशः। अतः सूक्ष्मतायाः तारतम्यता। तथैव इन्द्रियाणि यद्यपि सूक्ष्मानि एव सन्ति, परन्तु मनः बुद्धिः इत्यादि दृष्ट्या
इन्द्रियाणि अपि स्थूलानि इति वक्तुम् अत्र शब्दप्रयोगः कृतः अस्ति। स्थूलानि आरभ्य इत्युक्ते सूक्ष्मानि सन्ति यद्यपि इन्द्रियाणि, परन्तु तेषाम् अपेक्षया स्थूलमिति कृत्वा स्थूलानि आरभ्य सूक्ष्मतारतम्यक्रमेण ततः ततोपि सूक्ष्मम् इति तारतम्यक्रमेण प्रत्यगात्मतया इत्युक्ते अत्र देहः यथा प्रत्यगात्मतया तथैव इन्द्रियाणि प्रत्यगात्मतया तस्यापि प्रत्यगात्मा मनः तस्यापि प्रत्यगात्मा बुद्धिः अन्ततो गत्वा प्रत्यगात्मा स्वयं चैतन्यं ब्रह्म परमात्मा इति अधिगमः कर्तव्यः। अर्थात परमात्मनः अवगमन पर्यन्तं तत्र एतद् यदस्ति तद् ज्ञातव्यं भवति, यतो हि एतदेव सर्वम् अत्र उपाधिरूपेण वर्तते। एकैक कंचुक प्रवेशः इति उच्यते। प्रथमम् आत्मा, आत्मनि अंतःकरणस्य प्रवेशः, अंतःकरणे बुद्धिः, अंतःकरणं बुद्धि द्वारा विस्तारं प्राप्नोति, बुद्धिः मनसा, मनः इंद्रियाणि, इंद्रियेभ्यः विषयाः, ते विषयाः एव भोगरूपेण सन्ति। एवं संपूर्ण व्यवहारः अस्ति। तान् व्यवहारान् अधिकृत्य एव सर्वेषाम् अत्र वृथा तादात्म्यमस्ति, अहंकारः अस्ति। अतः तस्य प्रथमं बोधः प्राप्तव्यः इति कृत्वा अत्र सूक्ष्मतारतम्यक्रमेण प्रत्यगात्मनः वर्णनं क्रियते इति तात्पर्यमस्ति। अर्थात अस्माकं पुरतः स्थूल पदार्थाः एव साधारणतया दृष्टिपथम् आयान्ति इति सत्यम्। स्थूलं ग्रहीतुम् एव अभ्यासः, अस्माकम् अभ्यासः अपि स्थूलं सर्वं ग्रहीतुमेव जातः अस्ति। चक्षुद्वारा रूपं पश्यामः, श्रोत्रद्वारा शब्दं शृणुमः, घ्राणेन्द्रियद्वारा वयं घ्राणं सर्वम् एकैकं गन्धमित्यादिकं गृह्णीमः। आहत्य कर्मेन्द्रियैः अपि वस्तूनां ग्रहणम्, इन्द्रियैः अपि विषयग्रहणं, वस्तूनां ग्रहणं सर्वैः ज्ञानेन्द्रियैः वा कर्मेन्द्रियैः वा इति अस्माकं सर्वेषाम् अभ्यासः अस्ति। बुद्धिः सूक्ष्मं ग्रहीतुम् असमर्था अस्ति। तत्र सूक्ष्मं किम् इति ग्रहीतुम् असमर्था जाता अस्ति इति सामान्यं सर्वेषाम्। इदानीम् आत्मतत्त्वं न तु तथा स्थूलं यथा नदी पर्वतादिकम् अस्ति। आत्मतत्त्वं तु अत्यन्तं सूक्ष्मं। तद् ग्रहीतुं बुद्ध्या एव शक्यते ग्रहणं, परन्तु बुद्धिः शुद्धा अपेक्षिता अस्ति। यदि शुद्धा बुद्धिः अस्ति तर्हि शुद्धा सूक्ष्मा च बुद्धिः एव तदात्मतत्त्वं ग्रहीतुं शक्नोति। अत्र विचारणीयमेतत् यत् बाह्यविषयेषु कदापि कस्यापि संशयः न भवति यदेतद् अहमेव इति। अर्थात बाह्यं किमपि वस्तु दृष्ट्वा अहमस्मि इति अहमिति संशयः भवति न भवति। बाह्य पदार्थं तावदेव, यद्यपि पुत्रेषु अपि तादात्म्यता भवति, परन्तु पुत्रं स्वीकृत्य अयं मम पुत्रः न तु अहम् इति कोऽपि न वदति, अहमेव अस्मि इति न वदति। कदाचित् मम पुत्रः गच्छति अहमेव अस्मि इति चिन्तयतु एवं वक्तुं शक्नोति, परन्तु मम पुत्रं स्वीकृत्य अहमेव इति कोऽपि न वदति। अर्थात बाह्य पदार्थाः ये सन्ति, विषयाः ये सन्ति, तान् विषयान् स्वीकृत्य तु बुद्धिः अहम् इति पदप्रयोगं न करोति।
एतदहमेव इति न वदति, परं शरीरतः बुद्धिपर्यन्तम् एतेपि पदार्थाः, शरीरतः आरभ्य बुद्धिपर्यन्तं सर्वे पदार्थाः अपि अनात्म क्षेत्रेव। यथा बाह्यं सर्वम् अनात्मानं तथैव एतदपि अनात्मा एव अस्ति। देहः अनात्मा एव अस्ति, बुद्धिः अनात्मा एव अस्ति। बाह्य विषयेषु तादात्म्यं नास्ति, परन्तु देहादिकं स्वीकृत्य देहादिकं यदस्ति तत्र तु आत्मबुद्धिः भवति। अतः शरीरतः बुद्धिपर्यन्तं कदाचित् अहं, कः वदति? अहं वदामि, देहं स्वीकृत्य गच्छति, नाम स्वीकृत्य गच्छति। कदाचित् किं करोति? मम नेत्रं कार्यं न करोति, मम कर्णः कार्यं मम कर्णः कार्यं न करोति, मम देहः स्वस्थः। कदाचित् अहं, कदाचित् मम इति एवं प्रकारेण द्विधा व्यवहारं करोति। अर्थात् कदाचित् अहं कदाचित् मम इति तादात्म्यं भवति। तस्मात् स्थूल इंद्रियेभ्यः आरभ्य प्रत्यगात्मानं यावत् सूक्ष्मत्वतारतम्यं निर्दिशति अत्र मंत्रद्वारा श्रुतिः यमराज मुखेन। तस्य मंत्रस्य अर्थम् अनन्तरं पश्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवाद स्वामी। धन्यवाद। विक्षेपार्थं क्षम्यतां स्वामीजी, सर्वेभ्यः क्षमस्व। विक्षेपः अभवत्। करणीयं भवति। धन्यवाद स्वामी जी। ओम धन्यवाद स्वामी जी। स्वामी जी नमो नमः। नमो नमः। महोदय, एतत् सर्वं ज्ञातुम् एकजन्म पर्याप्तं नास्ति किल? भवती पूर्वजन्मतः कुर्वती अस्ति इति चिन्तयतु। अस्माकं सर्वेषां तथा। अतः एतत् अन्तिममस्ति इति विचिन्त्य व्यवहारं करोतु, चिन्ता मास्तु। अस्तु, मया अद्य किञ्चित् गन्तव्यमस्ति, अतः अनन्तरं मिलामः। इतः परं दीपावलीनिमित्तं कक्षाद्वये अवकाशः भविष्यति। रविवासरे अवकाशः। नीलभगिनी समय परिवर्तनमपि सूचयिष्यति। स्वामीजी, रविवासरे कक्षा भविष्यति किल? न, इदानीं नास्ति। अस्तु, अस्मिन् सप्ताहे अपि अस्तु। तर्हि कक्षात्रयं नास्ति। यतोहि दीपावली समय पश्यतु, धनेश भगिन्या गृहाद्येव दीपावली आरब्धा आसीत्। क्षम्यतां स्वामीजी।